दशमस्कन्धः अथ चतुःपञ्चाशत्तमोऽध्यायः 54th chapter। श्रीशुक उवाच इति सर्वेषु संरब्धा वाहनारुह्यदंशिताः द्वैर्बलैः परिक्रान्तान् वेयुर्धृतकार्मुकाः पतत आलोक्य यादवानीकयूथपाः तत्सम्मुखा राजन् विस्फूर्य स्वधनुषींचिते पृष्ठे गजस्कन्धे रथोपस्थे च कोविदाः शरवर्षाणि मेघा आदृश्वपो यथा बलं शरासारैः छन्नं वीक्ष्य सुमध्यमा क्रीडमैक्षत्तद्वक्त्रं भयविह्वललोचना भगवानागमास्म भैर्वामलोचने विमुह्यति अधुनैवैतत्तावकैशात्रवं बलम् तेषां तद्विक्रमं वीरागद संकर्षणादयः नृत्यमानानाराचैः जघ्नुर्हयगजान् रथा
शिरांसि रतिनामश्विनां गदिनां भुवि वेदस्विनामश्विनां गदिनां भुवि वेदस्विनामश्विनां गदिनां भुवि कुण्डलकिरीटानि सोष्णीषानि च कोटिशः सकण्डलकिरीटानि सोष्णीषानि च कोटिशः सकण्डलकिरीटानि सोष्णीषानि च कोटिशः वेदस्विनामश्विनां गदिनां भुवि सकण्डलकिरीटानि सोष्णीषानि च कोटिशः सासि गदेश्वासकरमा पूर्वोऽङ्घ्रयः हस्तास्तादिगदेश्वासाकरः पूर्वोऽङ्घ्रयः हस्तास्तादिगदेश्वासाकरः पूर्वोऽङ्घ्रयः अश्वाश्वतरनागोष्ठखरमध्यशिरांसि च अश्वाश्वतरनागोष्ठखरमध्यशिरांसि च अश्वाश्वतरनागोष्ठखरमध्यशिरांसि च हस्तास्तादिगदेश्वासाकरः पूर्वोऽङ्घ्रयः अश्वाश्वतरनागोष्ठखरमध्यशिरांसि च यमानबलानीका वृष्टिभिः जयकाङ्क्षिभिः हन्यमानबलानीका वृष्टिभिः जयकाङ्क्षिभिः हन्यमानबलानीका वृष्टिभिः जयकाङ्क्षिभिः माजानो विमुखा जग्मुः जरासन्दपुरःसराः राजानो विमुखा जग्मुः जरासन्धपुरःसराः राजानो विमुखा जग्मुः जरासन्धपुरःसराः हन्यमानबलानीका वृष्टिभिः जयकाङ्क्षिभिः राजानो विमुखा जग्मुः जरासन्धपुरःसराः शिशुपालं समभ्येत्य हृदनारनिवातुरम् शिशुपालं समाभ्येत्य हृदनारमिवातुरम् शिशुपालं समभ्येत्य हृदनारमिवातुरम् तत्विषं गतोत्साहं शुच्यद्वदनमब्रुवन् नष्टद्दिनं गतोत्साहं शुष्यद्वदनमब्रुवन् नष्टद्दिनं गतोत्साहं शुष्यद्वदनमब्रुवन् शिशुपालं समभ्येत्य हृदनारमिवातुरम् नष्टद्दिनं गतोत्साहं शुष्यद्वदनमब्रुवन् भो पुरुषशार्दूलदौर्मणत्यमिदं त्यज ओ भो पुरुषशार्दूलदौर्मणस्यमिदं त्यज ओ भो पुरुषशार्दूलदौर्मणस्यमिदं त्यज प्रिया प्रिययो राजन्निष्ठा देहिषु दृश्यते न प्रिया प्रिययो राजन्निष्ठा देहिषु दृश्यते न प्रिया प्रिययो राजन्निष्ठा देहिषु दृश्यते भो भो पुरुषशार्दूलदौर्मणस्यमिदं त्यज न प्रिया प्रिययो राजन्निष्ठा देहिषु दृश्यते दारुमगीयोषिधृत्यते सुहकेच्छया दारुमयी योषिन्नृत्यते कुहकेच्छया यथा दारुमयी योषिन्नृत्यते कुहकेच्छया एवम् ईश्वरतन्त्रोऽयम् अमीहते सुखदुःखयोः एवम् ईश्वरतन्त्रोऽयम् मीहते सुखदुःखयोः एवम् ईश्वरतन्त्रोऽयम् मीहते सुखदुःखयोः यथा दारुमयी योषिन्नृत्यते कुहकेच्छया एवम् ईश्वरतन्त्रोऽयम् मीहते सुखदुःखयोः पूरे सप्तदशाहं वै संयुगानि पराजितः सौरे सप्तदशाहं वै संयुगानि पराजितः सौरे सप्तदशाहं वै संयुगानि पराजितः त्रयोविंशतिसैन्यैः जित्य एकमहं परम् त्रयोविंशतिभिः सैन्यैः जित्य एकमहं परम् त्रयोविंशतिभिः सैन्यैः जित्य
एकमहं परम् शौरे सप्तदशाहं मे संयुगानि पराजितः त्रयोविंशतिभिः सैन्यैः जिज्ञे एकमहं परम् तथाप्यहं न शोचामि न प्रहृष्यामि कर्हिचित् तथाप्यहं न शोचामि न प्रहृष्यामि कर्हिचित् तथाप्यहं न शोचामि न प्रहृष्यामि कर्हिचित् ज्ञानेन दैवयुक्तेन जानन् विद्रावितं जगत् कालेन दैवयुक्तेन जानन् विद्रावितं जगत् कालेन दैवयुक्तेन जानन् विद्रावितं जगत् तथाप्यहं न शोचामि न प्रहृष्यामि कर्हिचित् कालेन दैवयुक्तेन जानन् विद्रावितं जगत् अधुनापि वयं सर्वे वीरयूथपयूथपाः अधुनापि वयं सर्वे वीरयोधपयोधपाः अधुनापि वयं सर्वे वीरयोधपयोधपाः संरञ्जिता पल्गुतन्त्रैः यदुभिकृष्टपालितैः कालिका फल्गुतन्त्रैः कृष्णपालितैः पराजिता फल्गुतन्त्रैः कृष्णपालितैः अधुनापि वयं सर्वे वीरयोधपयोधपाः पराजिता फल्गुतन्त्रैः कृष्णपालितैः भवो जिज्ञुरधुना काल आत्मानुसारिणी त्रिभवोदिज्ञरधुनाकालात्मानुसारिणी त्रिभवोदिज्ञरधुनाकालात्मानुसारिणी तदा वयं विजेष्यामो यदा कालः प्रदक्षिणः तदा वयं विजेष्यामो यदा कालप्रदक्षिणः तदा वयं विजेष्यामो यदा कालप्रदक्षिणः त्रिभवोदिज्ञरधुनाकालात्मानुसारिणी तदा वयं विजेष्यामो यदा कालप्रदक्षिणः एवं प्रबोधितो मित्रैः कैद्योगात् सानुगः पुरम् एवं प्रबोधितो मित्रैः चैद्योगात् सानुगः परम् एवं प्रबोधितो मित्रैः चैद्योगात् सानुगः पुरम् अतशेषाः पुनस्तेऽपि ययुस्त्वं स्वं पुरं नृपाः हतशेषाः पुनस्तेऽपि ययुस्त्वं पुरं नृपाः हतशेषाः पुनस्तेऽपि ययुस्त्वं पुरं नृपाः एवं प्रबोधितो मित्रैः चैद्योगात् सानुगः पुरम् हतशेषाः पुनस्तेऽपि ययुस्त्वं पुरं नृपाः पृथ्वी तु राक्षसोद्वाहं कृष्णद्भिरसहंससुः रुक्मीतुराक्षसोद्वाहं कृष्णद्विहसंसुषो कृष्णकोन्वगमत्कृष्टम् अक्षौ विन्यावृतो बलिः शोहिन्यावृतो बले कृष्णतोन्मकृष्णमक्षोहिन्यावृतो बले रुक्मीतुराक्षसोद्वाहं कृष्णद्विहसंसुषो कृष्णतोन्मकृष्णम् अक्षोहिन्यावृतो बले यमर्षीषु संरब्धः शृण्वतां सर्वभूभुजा यमर्षेषु संरब्धा शृण्वतां सर्वभूभुजाम् यमर्षेषु संरब्धा शृण्वतां सर्वभूभुजाम् प्रतिजज्ञे महाबाहुः दंशितश्च सरासनः प्रतिजज्ञे महाबाहो दंशितस्रशरासनः प्रतिजज्ञे महाबाहो दंशितस्रशरासनः रुक्म्यवर्षेषु संरब्धः शृण्वतां सर्वभूभुजाम् प्रतिजज्ञे महाबाहो दंशितस्रशरासनः हत्वा
समरे कृष्णम् अप्रत्यूह च रुक्मिणी आहत्वा समरे कृष्णम् अप्रत्यूह च रुक्मिणीम् आहत्वा समरे कृष्णम् अप्रत्यूह च रुक्मिणीम् कुण्डिनम् न प्रवेक्ष्यामि सत्यमेतद्ब्रवीमि वः कुण्डिनम् न प्रवेक्ष्यामि सत्यमेतद्ब्रवीमि वः कुण्डिनम् न प्रवेक्ष्यामि सत्यमेतद्ब्रवीमि वः आहत्वा समरे कृष्णम् अप्रत्यूह च रुक्मिणीम् कुण्डिनम् न प्रवेक्ष्यामि सत्यमेतद्ब्रवीमि वः देवये नमः हरे